ॐ आदिदेव नमस्तुभ्यं प्रसीद मामो भास्करं दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्व रथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रयीगुणं स महासुरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् गृह्णीतं तेजःपूर्णं च वायुमाकाशमिव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं सर्वपापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतं नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ आदिदेव नमस्तुभ्यं प्रसीद मामो भास्करं दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्व रथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रयीगुणं च महासुरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् गृह्णीतं तेजःपूर्णं च वायुमाकाशमिव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतं नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् ॐ आदिदेव नमस्तुभ्यं प्रसीद मामो भास्करं दिवाकर नमस्तुभ्यं प्रभाकर नमस्तुते सप्ताश्व रथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रयीगुणं च महासुरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् गृह्णीतं तेजःपूर्णं च वायुमाकाशमिव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रहरं देवं
तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरमदेवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगन्नाथं ज्ञानविज्ञानमोक्षदं महापापहरमदेवं तं सूर्यं प्रणमाम्यहम् महापापहरमदेवं तं सूर्यं प्रणमाम्यहम् महापापहरमदेवं तं सूर्यं प्रणमाम्यहम् महापापहरमदेवं तं सूर्यं प्रणमाम्यहम्